श्री परमात्मने नमः अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः ससंन्यासी च योगी च न निरग्निर्न चाक्रियः यम् सन्यासमिति प्राहु योगं तं विद्धि पाण्डव नह सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव शमःकारणमुच्यते यदा हु न कर्म स्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसाधयेत् आत्मैव ह्यात्मनो रात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वरतेतात्मैव शत्रुव जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोषणसुखदुःखे तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्म काञ्चन सुरुन्मित्रायुदासीन मध्यस्थ द्वेषबन्धुः साधुष्वपि च पापेः समबुद्धिर्विशिष्यते योगीन्दीत सतता मात्मानं रहसि स्थितः एकाकीयतचित्तात्मा निराशीर परिग्रह शुचौदेशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचम् चैराजन कुशोत्तरम् तत्रैकाग्रम् मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्या द्योगमात्मा विशुद्धये समं कायशिरो ग्रीवम् धारयन्न स्थिरः सम्प्रेक्षणासिकाग्रं स्वम् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारिव्रते स्थितः मनसंयम्यमच्चित्तो युक्ताऽसीत मत्पर युञ्जन् सदात्मानं योगी विगतकल्मि योगी नियतमानसः शान्तिं निर्वाण परमा मत्संस्थामधिगच्छति मत नात्यश्नतोस्तु योगोऽस्ति न ना चैकान्तमनश्नतः न स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मना यत्रोपरमते चित्तम् निरुद्धं योगसेवया यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्त बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायम् स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभम् मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसाधितम् स निश्चयेन योक्तव्यो योगो निर्विचेतसा सङ्कल्पप्रभवान् कामास् त्यक्त्वा सर्वान् शेखतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनै शनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मन कृत्वा न किञ्चिदपि चिन्तये यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततोैतदात्मन्येव वशं मयि प्रशान्तमनसंहेन योगिनम् सुखमुत्तमम् उपैति शन्तरजसम् ब्रह्मभूतमकल्महम् युञ्जन्निवं सदात्मानं योगी विगतकल्महः सुखेन ब्रह्म संस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो व्योमा भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन ये तस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मन कृष्ण प्रमाथि बलवद्रुडम् तस्याहं निग्रहं मन्ये वायोरिवसुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः तु यतता शक्यो वाप्तुमुपायतः अर्जुनोवाच आयतिश्रद्धयोपेतो योगाच्च नितमांसः अप्राप्य योगसंसिद्धिम् कामगतिं गति गच्छति कच्चिन्नो भय विभ्रष्ट छिन्ना भ्रमी अप्रतिष्ठो महाबाहो विमूढ़ो ब्रह्मण पथि संशयं संशयम् कृष्ण छेत्तुमरहस्य शेखत त्वदन्य संशयस्यास्य छेत्तानो युपपद्यते श्री भगवाच पार्थ नैवेह ना मुद्र विद्यते नहि कल्याण कृत कश्चे दुर्गति गति प्राप्य पुण्यकृता लोका नुहिवा शाश्वती सुचीना श्रीमता योग भ्रष्टो भी जायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूय संसिद्धौ कुरु पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि स जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते प्रयत्नादतमानस्तु योगी संशुद्ध कि अनेकजन्म संसिद्धाति परं गतिं तपसि तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः धर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुना योगिनामपि सर्वेहानान्तरात्मना श्रद्धावान् वजते यो मां समेयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्म विद्याया योग शास्त्रे श्री कृष्णार्जुन सामादे नाम शष्टो ध्याया हरि ओम तत्सा